नमो नमः बंधवः सिद्धांत कौमुद्याः द्वादि प्रकरण पाठे अद्य कः पाठः वर्तते अद्य कियन्तः पाठाः वर्तते तत्र भवतां समेषां स्वागतम् अस्ति। विगते पाठे 92तमे लडविलाशे इति धातुपर्यन्तं धातूनां रूपाणि उक्तानि। ततः अग्रे अद्य कडमदे इत्यारभ्य यथाशक्यं धातूनां रूपाणि उच्यन्ते। कड धातु मदे अर्थे वर्तते लटिति पिशपि कडति। लटि लकारे कडति कडतः कडन्ति कडसि कडथः कडथ कडामि कडावः कडामः। लिटि चकाड चकडतुः चकडुः चकडिथ चकडतुः चकड चकाड चकड चकडिव चकडिम। लुटि कडिता लिटि कडिष्यति लोटि कडतु लङि अकडत विधिलिंगि कडेत आशीर्लिंगि कड्यात लुङि अकाडित अकडित लिंगि अकडिष्यात्। कडी इत्येके केषाञ्चिन् मते इदित् धातुः वर्तते कडी इदित्वात् नुमि कंड इति धातुर्भवति। तस्य लटि कंडति लिटि चकंड चकंडतु चकंडु लुटि कंडिता लिटि कंडिष्यति लोटि कंडतु लङि अकंडत विधिलिंगि कंडेत आशीर्लिंगि कंड्यात लुङि अकंडित लिंगि अकंडिष्यात्। गडी वदनैक देशे वदनं मुखं तस्य एक देशः वदनैक देशः वदनैक देश शब्देन तद व्यापारो गृह्यते। मुखैक देशस्य यः व्यापारः संकेतादिः अक्षणा वा भ्रुवा वा स संकेतादि व्यापारः अत्र गृह्यते। गडी धातुः इदित् वर्तते इदित्वात् नुमागमे कृते गण्ड इति रूपं भवति। तस्य लटि लकारे गण्डति गण्डतः गण्डन्ति गण्डसि गण्डथः गण्डथ गण्डामि गण्डावः गण्डामः। लिटि जगण्ड जगण्डतुः जगण्डुः जगण्डिथ जगण्डथुः जगण्ड जगण्ड जगण्डिव जगण्डिम। लुटि गण्डिता लिटि गण्डिष्यति लोटि गण्डतु लङि अगण्डत विधिलिंगि गण्डेत आशीर्लिंगि गण्ड्यात् लुङि अगण्डीत लिंगि अगण्डिष्यात्। इति चवर्गीयान्ताः चवर्गान्ताः धातवः ये उक्ताः आदौ शौट्री गर्भे इत्यारभ्य गडी बदनैक देशे इति पर्यन्तं प्रायः 270 धातवः सन्ति। तेषां रूपाणि उक्तानि। अग्रे पुनः आत्मनेपदिनः आयान्ति पर्यायशः। एक बारं परस्मैपदिनः फिर द्वितीय बारं आत्मनेपदिनः पुनः परस्मैपदिनः पुनः आत्मनेपदिनः कदाचित् मध्ये उभयपदिनः अपि आगमिष्यन्ति। अग्रे उच्यते अथ पवर्गीयान्ताः। अग्रे ये धातवः उच्यन्ते ते पवर्गीयान्ताः पकारान्ताः फकारान्ताः बकारान्ताः भकारान्ताः मकारान्तश्च स्युः। तत्र अनुदात्तेतः स्तोभत्यन्ताश्चतुस्त्रिंशत्। अग्रे उच्यमानेषु धातुषु चतुस्त्रिंशत् धातवः संख्यायाम् अनुदात्तेतः सन्ति।
अनुदात्तेत्वात् आत्मनेपदिनः सन्ति अनुदात्तन्यत आत्मनेपदम् इति सूत्रेण कम कम धातुम आदाय उच्यते स्तोभत्यन्ताः अन्ते एतेषु धातुषु चतुस्त्रिंशति अंतिमः धातुः भविष्यति ष्टुभु प्रतिबंधे स्तोभते एतद् धातु पर्यन्तं सर्वे धातवः पवर्गीयान्ताः सन्ति किंच आत्मनेपदिनः सन्ति। तत्र प्रथमः कः अस्ति उच्यते तिप्रि तेप्रि ष्टिप्रि ष्टेप्रि शरणार्थाः शरणे अर्थे चत्वारः धातवः सन्ति चत्वारोऽपि ऋजितः सन्ति सर्वेषु ऋडिकारस्य इत् संज्ञा अस्ति तस्य फलं किं भवति ऋडित्वात् नागलोपि शास्त्रप्रदिताम् इत्यनेन चङ् परेणिचि उपधायाः ह्रस्वस्य निषेधो भवति। तिप् धातोः रूपाणि वक्तव्यानि लघुपदः अस्ति लघुपदत्वात् गुणविषये उपधा गुणो भवति इकारस्य एकारः तर्हि लटि रूपाणि भवन्ति तेपते तेपेते तेपन्ते तेपसे तेपेथे तेपद्वे तेपे तेपावहे तेपामहे। लिटि लकारे अत्र केचित् शब्दाः सन्ति आद्यः अनुदात्तः आद्यः कः तिप् धातुः अयम् अनुदात्तो वर्तते तस्य फलं किम् अनुदात्तः भवति अनिट् एका च उपदेशेऽनुदात्तात् इत्यनेन इण निषेधो भवति वलादे आर्धातुकस्य उपदेशे यो एकाच् अनुदात्तश्च अयं तिप् धातुः उपदेशे एकाच् अपि वर्तते अनुदात्तोऽपि वर्तते अतः अनुदात्तत्वात् अनिट् अस्ति अयं धातु लुडादिषु लकारेषु इडागमो न भविष्यति तासेः स्यस्य सिचः एतेषां वलाद्यार्धातुकानाम् इडागम निषेधो भविष्यति। लिटि लकारे तु भविष्यति क्रादिनियमेन से प्रत्ययस्यापि थासः आदेशः यः से वही मही प्रत्यययोरपि इडागमो भवति क्रादिभ्यः एव लिटि नान्यत्र लिटि लकारे इन निषेधो भवति चेत् क्रादिभ्यः एव भवति अन्येभ्यो न भवति क्रादि भिन्नः अयं धातुः थल विषयस्तु अयं नास्त्येव थल तु भवति परस्मैपदे शिपः स्थाने अयं तु आत्मनेपदी अस्ति स्यादपि यदि परस्मैपदी तथापि नायम् अजन्तः नापि अकारवान् तथापि भारद्वाज नियमः अत्र प्रवर्तितो न भविष्यत् परन्तु अयम् आत्मनेपदी वर्तते अतः थल विषयो नास्ति भारद्वाज नियमस्य कापि चर्चैव नास्ति क्रादि नियमेन लिटि लकारे त्रयाणाम् अपि त्रयाणां चतुर्णां द्वे इत्यपि वर्तते स्वे द्वे वहे महे एतेषां चतुर्णाम् अपि वलाद्यार्धातुकानाम् इडागमो भवति नित्यम् अतः लिटि रूपाणि भवन्ति तितिपे तितिपाते तितिपिरे तितिपिषे तितिपाथे तितिपिद्वे तितिपे तितिपिवहे तितिपिमहे।
शिरस्वामी तु अयम सेठ इति बभ्राम। शिरस्वामी नाम का यह आचार्य तस्य भ्रमः संजातः यत् अयं धातुः अनुदात्तो नास्ति अनिट नास्ति अपितु सेठ वर्तते इति स तस्य भ्रमः अस्ति। अतः तिप धातोः लटि तेपते लिटि तितिपे इति रूपद्वयम् उक्तम्। तितिपे इति स्मारितं यत् क्रादिनियमात् अत्र इडागमो भवति। कुत्र तितिपिषे इत्यत्र। तितिपे इति तु एकवचने रूपम् तस्य स्थाने एष आदेशः श बलादिर्नास्ति बलादिरस्ति कः थासः आदेशः से द्वे वहे महे एतेषां सर्वेषां भवति इडागमः क्रादिनियमेन रूपाणि तु उक्तानि एव। अग्रे लुडादिषु लकारेषु इडागमो न भविष्यति। अतः लुटि लकारे रूपाणि भवन्ति तेप्ता तेप्तारौ तेप्तारः तेप्तासे तेप्ता साथे तेप्ता द्वे तेप्ताहे तेप्तास्वहे तेप्तास्महे। एवमेव लृटि रूपाणि तेप्स्यते तेप्स्येते तेप्स्यन्ते तेप्स्यसे तेप्स्येते तेप्स्यद्वे तेप्स्ये तेप्स्यावहे तेप्स्यामहे। लोटि तेपतां तेपेतां तेपन्तां तेपस्व तेपेतां तेपध्वं तेपै तेपावहै तेपामहै। लङि अतेपत अतेपेतां अतेपन्त अतेपथाः अतेपेतां अतेपध्वं अतेपे अतेपावहि अतेपामहि। विधिलिंगी तेपेत तेपेयातां तेपेरन् तेपेथा तेपेयाथां तेपेध्वं तेपेय तेपेवहि तेपेमहि। अग्रे लुङि लकारे रूपाणि वक्तव्यानि तत्र सिचः कित्वार्थं कित् संज्ञा विधानार्थं सूत्रमस्ति तत् सूत्रम् उद्ध्रियते। किं लिङ् सिचावात्मने पदेषु। सूत्रेऽस्मिन् पदद्वयं वर्तते। लिङ् सिचौ प्रथमा द्विवचनान्तम् आत्मने पदेषु सप्तमी बहुवचनान्तम्। अत्र कानि कानि पदानि अनुवर्तनीयानि। इको झल् इति सूत्रम् अनुवर्तनीयं तत्र पदद्वयम्। इकः इति षष्ठ्यन्तं झल् इति प्रथमान्तम्। उभयत्रापि एकवचनं वर्तते। हलन्ताच्च इति तदग्रे सूत्रमस्ति तदपि अनुवर्तनीयम्। किंच असंयोगाल् लिट् कित् इति सूत्रात् कित् इति अनुवर्तनीयम्। अतः अनेन सूत्रेण कित् विधीयते कित् संज्ञा विधीयते। कस्य कित् संज्ञा विधीयते। लिङ् सिचोः लिङ् सिचौ कितौ भवतः। अत्र वर्तते लिङ् सिचौ कित् इति अनुवृत्तं। लिङ् सिचौ इत्यनुसारेण द्विवचनान्ततया कित् इति पदं विपरिवर्तनीयं। तर्हि वाक्यं भवति लिङ् सिचौ कितौ स्तः। लिङ् अपि कित् भवति सिच् अपि कित् भवति। कः लिङ् कित् भवति। कश्च लिङ् कश्च सिच् कित् भवति। सर्वे लिङ्गः सर्वे सिचस्तु कितो न भवन्ति। कः भवति कित्। तत्र उच्यते आत्मने पदेषु। आत्मने पदेषु परेषु सत्सु यः सिच् लिङ् इति न। लिङ्गः परः आत्मने पदं भवितुम् अर्हति
नहीं? लिंग स्थाने यह आदेशः तंग स एव आत्मनेपद संज्ञकः अस्ति। तस्मात् परस्तु आत्मनेपदं न भवति। अतः असंभवात् आत्मनेपदेषु इति लिंगा न संयुज्यते। केन संयुज्यते? केवलं सिचा। आत्मनेपदेषु सत्सु सिच भवति कित्। सिच प्रत्ययः लुङि लकारे आत्मनेपदे एव किद् भवति, परस्मैपदे न। पुनः कीदृशौ लिङ्सिचौ कितौ भवतः तत्र वक्तव्यम् इकः। इकः इत्यत्र षष्ठ्येकवचनं वर्तते। अत्र आचार्यैर्व्याख्यातं यत् षष्ठ्याः विभक्तेः अर्थः अस्ति सामीप्यसम्बन्धः। सामीप्यं सम्बन्धः स षष्ठ्यर्थः। तर्हि इकः इत्यस्य अर्थः कः? इक् समीपः। अत्र षष्ठ्यर्थ समीपस्य अन्वयः कुत्र कार्यः? हलन्ताच्च इति सूत्रे यत् हल् पदं तत्र समीपार्थस्य अन्वयः कर्तव्यः। तर्हि अर्थः कः भविष्यति? इक् समीपो यो हल्। इक् समीपवर्ती यो हल्। अतएव सूत्रस्य वृत्तौ उच्यते इक् समीपात् हलः। इक् समीपो यो हल् तस्मात्। हलः पंचमी अस्ति, तस्मात् हलः पंचमी अस्ति, अतः तस्मात् इत्युत्तरस्य इति परिभाषया अव्यवहित परत्वस्य अर्थस्य लाभो भवति। तस्मात् हलः अव्यवहित परौ तौ लिङ्सिचौ। पुनः कीदृशौ लिङ्सिचौ? झल् इत्यस्य सम्बन्धो योजनीयः। झल् शब्देन अत्र झलादिः गृह्यते। झलादि लिङ्सिचौ। झलादिः लिङ्, झलादिः सिच्। झलादित्वस्य उभयत्रापि अन्वयो भवितुम् अर्हति। झलादि शब्दस्य अन्वयः लिङ्गा अपि भवितुम् अर्हति। लिङ् अपि झलादिः भवितुम् अर्हति। आत्मनेपदे लिङ्गादेशस्य यदा स्युडागमो भवति तत्र सीय इति अवशिष्यते। स्युडागम सहितः यः लिङ्गादेशः आत्मनेपदे स झलादित् भवति। सकारः झल् अस्ति, स्युडागम विशिष्टः यः लिङ्गादेशः सः झलादिः संजातः। सिच् झलादिः अस्ति। यदि अनयोः इडागमो न भवति, यत्र इडागमः भवति तत्र इमौ झलादि न भवतः, अजादि भवतः। इडागमा भावे झलादिर्भवति लिङ्, झलादिर्भवति सिच्। अतः इदं सूत्रम् इडागमा भावे अनितां धातूनां प्रसंगे एव प्रवर्तते। एवं प्रकारेण सूत्रस्य अस्य अर्थः संजातः इक् समीपात् हलः परौ यौ झलादि लिङ् आत्मनेपद परः सिच्। पूर्वमेव उक्तम् आत्मनेपदेषु इत्यस्य सम्बन्धः सिचैव भवितुम् अर्हति, लिङ्गा भवितुम् नार्हति। तस्य स्वयं आत्मनेपदरूपत्वात्। एवं च सूत्रस्य अर्थः अवगतः। कौ कितौ भवतः लिङ्सिचौ। कीदृशौ लिङ्सिचौ? झलादि अनितां धातूनां प्रसंगे।
सेटां प्रसंगे एतौ जलादि न भवतः, अतः तत्र न प्रवर्तते इदं सूत्रम्। तो जलादि यौ लिङ् सिचौ तौ कितौ भवतः। पुनः सिच् कदा कित् भवति, यदा सिचः परः आत्मनेपदं भवति। आत्मनेपदेषु आत्मनेपदपरकः यः सिच् स भवति कित्। परस्मैपदपरकः सिच् कित् न भवति। पुनः कीदृशौ लिङ् सिचौ, तो यौ इक् समीपात् धलः परौ भवतः। यथा घटयतु अस्मिन्नेव धातौ, धातुः अस्ति तिप्, तत्र इक् वर्तते इकारः, तत् समीपवर्ती हल् वर्तते पकारः। इक् समीपः हल् अस्ति पकारः, तस्मात् पकारात् परः वर्तते आशीर्लिङि लकारे स्युडागम विशिष्टः तङ् अः सीयत यकारस्यापि लोपो भविष्यति तकारे परे सीत सीत इति तङ् वर्तते, लिङ्गादेशः लिङ् वर्तते, स जलादिः वर्तते। किञ्च इक् समीपात् धलः परः वर्तते। सूत्रार्थः घटितः, इक् वर्तते इकारः, तत् समीपवर्ती हल् वर्तते पकारः, तस्मात् परः झलादि झलादिः लिङ् वर्तते सीत, तस्य भवति कित्वम्। अनेन सूत्रेण कित्वात् किं भवति, तिपः धातोः प्राप्तस्य उगन्तलघुपदस्य च इति उपधागुणस्य निषेधो भवति। किङिति च ङिति किति ङिति प्रत्यये परे गुणवृद्धि न भवतः। गित् कित् ङिन् निमित्ते इगलक्षणे गुणवृद्धि न स्तः इति सूत्रार्थः। तेन गुणनिषेधेन तिप् सि त इति रूपम् अस्ति, सकारस्य सुडागमोपि भवति सुष्ठितोः, तिप् सि स त इति रूपं संजातम्। सि इत्यत्र इक् वर्तते ईकारः, तस्मात् परः यः प्रत्ययः आग प्रत्ययस्य त प्रत्ययस्य आगमः सकारः तस्य आदेश प्रत्यययोः इति षत्वं भवति। मूर्धन्यादेशः भवति, मूर्धन्यादेशे कृते रूपं भवति तिप् शिष्ट, मूर्धन्य षकार योगे तकारस्य ष्टुत्वं भवति। एवं च रूपं सिद्धं तिप् शिष्ट। यदि इदं सूत्रं न स्यात्, यदि अनेन सूत्रेण लिङ्गादेशस्य कित्वं न स्यात्, तर्हि गुणः स्यात्। गुणे कृते तेप् शिष्ट इति रूपं स्यात्। अनेन लिङ्गादेशस्य कित्वेन गुणनिषेधे तिप् शिष्ट इति रूपं सिद्ध्यति। तर्हि आशीर्लिङ्गि रूपाणि वक्तव्यानि। तिप् शिष्ट, तिप् सीयास्तां, तिप् सीरन्, तिप् शिष्ठाः, तिप् सीयास्तां, तिप् सीध्वं, तिप् सीय, तिप् सीवहि, तिप् सीमहि। लुङि एवं प्रकारेण रूपाणि सिद्धानि आशीर्लिङ्। इदानीं लुङि रूपाणि वक्तुम् अवशिष्यन्ते। लुङि रूपाणि उच्यन्ते, तत्र कः कार्यविशेषो भवति इत्युच्यते। लुङि झलो झलि इति सलोपः अतिप्त। अत्र लिङ्सिचावात्मनेपदेषु इत्यपि सूत्रं प्रवर्तते। तेन झलादेः सिचः कित् संज्ञा भवति, कित्वात् धातोः गुणनिषेधो भवति। तर्हि अ तिप् स त इत्यस्यां दशायां
झलु झलि इति सूत्रं प्रवर्तते। झल वर्तते पकारः, तस्मात् परः यः सकारः, सिचः सकारः, तस्य झलि तकारे परे लोपो भवति। यत्र यत्र झल परः अस्ति तत्र तत्र सकारस्य लोपो भवति। यत्र झल परो नास्ति, यथा आताम् इत्यत्र द्विवचने बहुवचने च अत इत्यत्र, तत्र सकार लोपो न भवति, वर्ण सम्मिलनं भवति। लिंग सिचावात्मने पदेषु इत्यनेन इक् समीपः यः हल् तिप् इत्यत्र पकारः, ततः परः यः आत्मने पद परः झलादिः सिच्। अत्र सिच् वर्तते, स आत्मने पद परः वर्तते। सिचः परः कः अस्ति? आत्मने पद संज्ञकः त आतां ज इत्यादयः प्रत्ययाः सन्ति। आत्मने पद परकः सिच् वर्तते, स च इडागमा भावे, इडागमस्य निषेधो भवति, यतो हि अयं धातुः अनुदात्तो वर्तते। इडागम निषेधे झलादिः सिच् अस्ति, अतः तस्य कित्वात् गुण निषेधो भवति। एवं प्रकारेण लुङि रूपाणि भवन्ति अतिप्त, अतिप्साताम्, अतिप्सत, अतिप्थाः, अतिप्साथाम्, अतिप्ध्वम्, अतिप्सि, अतिप्सुवहि, अतिप्स्महि। लिङि तत्र तु स्यो प्रत्यये परे गुणो भवति, तत्र तु कित्वं नास्ति। कित् संज्ञा तु आशीर्लिङि स्युड् विशिष्टस्य प्रत्ययस्य लिङः लुङि च सिचः झलादेः भवति। लृङि लकारे स्यो प्रत्यये धातोः गुणे रूपं भवति अतेप्स्यत्, अतेप्स्यत, अतेप्स्येताम्, अतेप्स्यन्त, अतेप्स्यथाः, अतेप्स्येथाम्, अतेप्स्यध्वम्, अतेप्स्ये, अतेप्स्यावहि, अतेप्स्यामहि। एवं च तिप् धातोः रूपाणि सर्वेषु लकारेषु उक्तानि। सूत्रार्थः स्पष्टतया निर्णीतः। तिप्सिष्ट, तिप्सियास्तां, तिप्सिरन् इति आशीर्लिङ्गि रूपाणि। लुङि झलो झलि इति सलोपः। अतिप्त, अतिप्साताम्, अतिप्सत इति यानि यानि विशिष्टानि रूपाणि तानि ग्रन्थकारेण उक्तानि। तिप् धातोः इमानि रूपाणि सन्ति। अग्रे धातुः अस्ति तेप् धातुः। अयं सेट् वर्तते, अनिट् केवलं तिप् वर्तते एतेषु। या अनिट् कारिका अस्ति तत्र तिपः पाठः अस्ति। मन्यहन्नाप क्षिप छुपी तप तिपस् तृप्यति दृप्यति। तप तिपस् तप तिप एतौ धातु अनुदात्तौ स्तः। तेप् तु सेट् अस्ति, तेपः पाठो नास्ति कारिकायां। मन्यहन्नाप क्षिप छुपी तप तिपस् तृप्यति दृप्यति। लिप लुप वप शप स्वप श्रीपी एते एव सन्ति पकारान्ताः। तेषु तिप् अस्ति। तेप्, स्टिप्, स्टेप् एते न सन्ति। तेप् धातुः सेट् वर्तते, अतः तेप् धातोः रूपाणि लटि तेपते, तेपेते, तेपन्ते, तेपसे, तेपेथे, तेपद्वे, तेपे, तेपावहे, तेपामहे। लिटि तितेपे, तितेपाते, तितेपिरे, तितेपिषे, तितेपाथे, तितेपिद्वे, तितेपे, तितेपिवहे, तितेपिमहे। लुटि तेपिता, तेपितारौ, तेपितारः, तेपितासे, तेपितासाथे, तेपिताद्वे, तेपिताहे, तेपितास्महे, तेपितास्महे। लिटि तेपिष्यते, तेपिष्यते, तेपिष्यन्ते, तेपिष्यसे, तेपिष्यते, तेपिष्यद्वे, तेपिष्ये, तेपिष्यावहे, तेपिष्यामहे। लङि अतेपत, अतेपेताम्, अतेपन्त, अतेपथाः, अतेपेथाम्, अतेपध्वम्, अतेपे, अतेपावहि, अतेपामहि। लोटि रूपाणि अवशिष्टानि। लोटि तेपताम्, तेपेताम्, तेपन्ताम्, तेपस्व, तेपेथाम्, तेपध्वम्, तेपै, तेपावहै, तेपामहै। लङि उक्तानि। विधिलिङि
ते पेत ते पे याताम ते पेरन ते पेथा ते पे याथाम ते पेध्वम ते पेय ते पे वही ते पे मही। आशीर्लिंगी तेपि शिष्ट तेपि श्रीयास्ताम तेपि शिरन तेपि शिष्ठा तेपि श्रीयास्ताम तेपि शीध्वम तेपि श्रीय तेपि श्री वही तेपि श्रीमयी। लुंगी अते पिष्ट अते पिशाताम अते पिशत अते पिष्ठा अते पिशाथाम अते पिध्वम अते पिशी अते पिश्वहि अते पिध्वम अते पिध्वम अते पिशी अते पिश्वहि अते पिश्मयी। लिंगी अते पिष्यत अते पिष्यताम अते पिष्यन्त अते पिष्यथा अते पिष्यताम अते पिष्यध्वम अते पिष्ये अते पिष्यावहि अते पिष्यामहि। एतौ यौ द्वौ धातु अवशिष्टौ अत्र तयोरपि रूपाणि वक्तव्यानि। उभौ अपि स्टिप्रि स्टेप्रि सोपदेशौ स्तः धात्वादेः शासः इति मूर्धन्यस्य दन्त्यादेशे ष्टुत्वनिवृत्तौ स्टिप् स्टेप् इति धातुरूपं भवति। तत्र तिप् तेप् इत्यत्र सकार सकारः आदिः योजनीयः। अन्यत् सर्वं समानं वर्तते। तिप् धातुः अनिट् अस्ति, अयं स्टिप् धातुः शेट् अस्ति। लटि स्तेपते स्तेपेते स्तेपन्ते स्तेपसे स्तेपेथे स्तेपद्वे स्तेपे स्तेपावहे स्तेपामहे। लिटि तिष्टिपे तिष्टिपाते तिष्टिपिरे तिष्टिपिषे तिष्टिपाथे तिष्टिपिद्वे तिष्टिपे तिष्टिपिवहे तिष्टिपिमहे। लोटि स्तेपिता लिटि स्तेपिष्यते लोटि स्तेपताम लंगी अस्तेपता विधिलिंगी स्तेपेत आस्तीर्लिंगी स्तेपिशिष्ट लुंगी अस्तेपिष्ट लिंगी अस्तेपिष्यत। एवं एव स्तेप धातुः लटि तथैव रूपाणि भवन्ति अस्यापि। यत्र गुणः भवति स्तिप् धातौ अत्र गुणस्य आवश्यकता एव नास्ति, गुणो न भवति। स्तेपते स्तेपेते स्तेपन्ते। लिटि रूप भेदः अस्ति द्वयोः। स्तिप् धातोः तिष्टिपे तिष्टिपाते तिष्टिपिरे, स्तेप् धातोः तिष्टेपे तिष्टेपाते तिष्टेपिरे, तिष्टेपिसे तिष्टेपाथे तिष्टेपिद्वे, तिष्टेपे तिष्टेपिवहे तिष्टेपिमहे। लोटि स्तेपिता समानं रूपं, लिटि स्तेपिष्यते समानं रूपं, लोटि स्तेपतां समानं, लङि अस्तेपत समानं, विधिलिंगि स्तेपेत समानं, आशीर्लिंगि स्तेपिशिष्ट समानमेव। लुङि अस्तेपिष्ट लिंगि अस्तेपिष्यत। एवं च एतेषां चतुर्णाम् आत्मनेपदिनां रूपाणि संजातानि। तेप्रि कंपने च अधिकः एकः अर्थः उक्तः। तेप्रि धातोः कंपने अर्थे अपि वर्तते। अत्रैव भवतु पाठविरामः। ओम शांति शांति शांति।